त्वमग्ने बृहद्वयो दधासि देवदाशुषे कविर्गृहपतिर्युवा सन ईळानया सह देव अग्ने दुवस्युवा चिकिद्विभानवावहः त्वया हस्विद्युजा वयञ्चोदिष्ठेन यविष्ठ्याः अभिष्मो वाजसातयेः और्बभृगुवच्छुचिमप्नवानवदाहुवेः अग्निं समुद्रवाससं हुवे वातस्वनं कविं पर्जन्यक्रन्द्यं सह अग्निं समुद्रवाससं आसवं सवितुर्यथा भगस्येव भुजिं हुवेः अग्निं समुद्रवाससं अग्निं वो वृधन्तमध्वराणां पुरुतमम् अच्छा नपत्रे सहस्वतेः अयं यथा न आभुवत्त्वष्टारूपेव तक्ष्याः अस्य क्रत्वा यशस्वता अयं विश्वा अभिश्रियो निर्देवेषु पत्यतेः आवाजीरुपनोगमल् विश्वेषामिहस्तु हि होतॄणाय यशस्तमम् अग्नियज्ञेषु पूर्व्यम् क्षीरं पावकशोचिषञ्ज्येष्ठो योदमेष्वाः दीदाय दीर्घश्रुत्तमः तमर्पन्तं न सानसिङ्गृणीः विप्रशुष्मिणम् मित्रं नयातयज्ञनम् उपत्वा जामयो गिरो देदिशतीर्हविष्कृता वायोरनीकेः अस्थिरन् यस्य त्रिधाः त्ववृतं बिर्हिस्तस्था वसन्दिनम् आपश्चिन्निदधापदम् पदं देवस्य मीलुषो नाधृष्टाभिरूतिभिः भद्रासूर्य इवोपदृक् अग्ने घृतस्य धीतिभिस्ते पानो देवशोचिषा आदेवान्वक्षियक्षिचः तन्द्वाजनन्दमातर कविन्देवासो अङ्गिराः हव्यवाहममर्त्यम् प्रचेतसन्त्वा कवेग्ने दूतं वरेण्यम् हव्यवाहं निषेदिरेः न हि मे अस्त्यज्ञानस्वधितिर्मनन्वतीः अथैतादृग्भरामितेः यदग्ने कानि कानि चिदाते दारूणि दध्मसि ताजुषस्वयविष्ठ्याः यदत्युपजिह्विकाय द्वम्रोः अतिसर्पति सर्वं तदस्तु ते घृतम् अग्निमिन्धानो मनसाधियं सचेतमत्या अग्निमीधे विवस्वभिः।